सम्भ्राजन्ति विराजन्त्याभे श्रीर्यातनो गृहे लक्ष्मीरास्तस्यजामकेतयामासकं दुर्जामसे सन्तशक्तिरस्तु समस्त सन्मङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यशुभमङ्गलानि भवन्तु करोमि हर नमः पार्वतीपतये हर हर महादेव हर जय बोलो माता महाराज्ञी की అమ్మా అందరూ కూడా మీ యొక్క గోత్రము మీ పేర్లు మీ యొక్క కుటుంబ సభ్యుల పేర్లు మనసులో చెప్పుకోండి. जरेस्मिन् सन्निधिं आयातु श्रीदेवी पूजार्थं दुर्गक्षेकारकाः कलशोदकेन पूजा द्रव्याणं प्रोक्ष्य देवम् आत्मानं प्रोक्ष्य तदात्मूर्यादो ध्यानम् అందరూ కూడా మనసులో అమ్మవారిని తలుచుకుని శ్రీమాత్రే నమః అనుకుంటూ జాగ్రత్తగా కుంకుమ త్రినయనాం మాణిక్యమౌలస్ఫురతు ताराणायकशेखरां स्मितमुखीं आपीनवक्षोरुहां पाणिभ्यामणिपूर्णरत्नचषकं पट्टुदिशतामृताब्दलहरी मध्ये विराजन्मणि द्वीपे कल्पकवाटिका परिवृते कादम्बवाद्युज्ज्वले रत्नस्तम्भसहस्रनिर्मितसभा मध्ये विमानोत्तमे चिन्तारत्नविनिर्मिते जननिते सिंहासनं भावये श्रीकालिकाम्बापरादेव्यै नमः रत्नसिंहासनं समर्पयामि मण्डलश्रीचक्रमध्यस्थितां बालार्कद्युतिभासुरां करतलैः पादाङ्कुशोऽबिभ्रतीं चापं बाणमपि प्रसन्नवदनाम् हरस्मितां भावये श्रीकालिकाम्बापरादेव्यै नमः पादयोः पाद्यं समर्पयामि ईशानादिशिवैकदिव्यफलकं रत्नासमं ते शुभम् आत्म कुंकुमचंदनादिभरितं चार्घ्यं स रक्ताक्षतं शुद्धैराचमनीयकं No, no, nalu perki కూర్చొని పోలా ఉండుమా అదైతే నచ్చకుందా